शंभवे शंभवे जमयो भवे मयो भवे च शंभवे शंभवे जमयो भवे शंभवति शंभवे जमयो भवे मयो भवे च जमयो भवे च जमयो भवे च जमयो भवे च मयो भवे च जमयो भवे मयो भवे च नमो नमश्च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च च नमः शंकराज शंकराज नमश्च च नमः शंकराज नमः शंकराज शंकराज नमो नमः शंकराज च शंकराज नमो नमः शंकराज च शंकराज च शंकराज शंकराज च मयस्कराज मयस्कराज च शंकराज शंकराज च मयस्कराज शंकराजेति शंकराज च मयस्कराज मयस्कराज च मयस्कराज च मयस्कराज च मयस्कराज च मयस्कराज च मयस्कराज मयस्कराज च नमो नमश्च मयस्कराज मयस्कराज च नमः मयस्कराजेति मयः कराज च नमो नमश्च च नमः शिवाज शिवाज नमश्च च नमः शिवाज नमः शिवाज शिवाज नमो नमः शिवाज च शिवाज नमो नमः शिवाज च शिवाज च शिवाज शिवाज च शिवदराज शिवदराज च शिवाज शिवाज च शिवदराज च शिवदराज शिवदराज च शिवदराज च शिवदराज च शिवदराज च शिवदराज च शिवदराज शिवदराज च नमो नमश्च शिवदराज शिवदराज च नमः शिवदराजेति शिवदराज च नमो नमश्च च नमस्तीर्थ्याज तीर्थ्याज नमश्च च नमस्तीर्थ्याज तत्सत्परमेश्वर चरणारविन्दार्पणमस्तु।